अध्यवोचदधिवक्ता प्रथमो देव्यो भिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्चया धान्यः अध्यवोचदधिवक्ता प्रथमो देव्यो भिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्चया धान्यः अध्यवोचदधिवक्ता प्रथमो देव्यो भिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्चया धान्यः अध्यवोचदधिवक्ता प्रथमो देव्यो भिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्चया धान्यः अध्यवोचदधिवक्ता प्रथमो देव्यो भिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्चया धान्यः अध्यवोचदधिवक्ता प्रथमो देव्यो भिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्चया धान्यः अध्यवोचदधिवक्ता प्रथमो देव्यो भिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्चया धान्यः अध्यवोचदधिवक्ता प्रथमो देव्यो भिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्चया धान्यः अध्यवोचदधिवक्ता प्रथमो देव्यो भिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्चया धान्यः अध्यवोचदधिवक्ता प्रथमो देव्यो भिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्चया धान्यः अध्यवोचदधिवक्ता प्रथमो देव्यो भिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्चया धान्यः अध्यवोचदधिवक्ता प्रथमो देव्यो भिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्चया धान्यः अध्यवोचदधिवक्ता प्रथमो देव्यो भिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्चया धान्यः